श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारपुरातनः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारपुरातनः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारपुरातनः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारपुरातनः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारपुरातनः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः। रमानाथो महीर्भर्ता भूधरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। श्रीकृष्णार्पणमस्तु।